त्रिचत्वारिंशः सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। वनं भग्नं मया चैत्यप्रासादो न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम्। चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कपिश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसङ्काशं प्रासादं हरियूथपः। बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः। सम्प्रधृष्य च दुर्धर्षं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। धृष्टमास्फोटयामास लङ्कान् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविज्जयतान् रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतान् सर्वरक्षसाम्। एवमुक्त्वा विमानस्थश्चैत्यस्थान् हरियूथपः। ननादभीमनिर्ह्रादो रक्षसान् जनयन् भयम्। तेन शब्देन महता चैत्यपालाः ययुः। गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिं पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः। आजघ्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः। आवर्त इव गङ्गायास्तोयस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसाङ्गणः। ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः। प्रासादस्य महन्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः। ततस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निः समभवत्प्रासादश्चाप्यदह्यत। दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः। स राक्षसशतं हत्वा वज्रेणीन्द्र इवासुरान्। अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत्। मादृशानां सहस्राणि विसृष्टानि महात्मनां। बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम्। अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः। दशनागबलाः केचिद्दशगुणोत्तराः। केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः।
सन्ति चौघबलाः केचिद्वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रासन्हर्यूथपाः ईदृग्विधैस्तु हरिभिर्वृतो दन्तनखायुधैः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरीलङ्का न यूयन्न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 43 सर्गः। 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरस्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुःशक्रधनुः प्रख्यं महद्रुचिरसायकं विस्फारयाणो वेगेन वज्राशनिसमस्वनं तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तन्तोरणविटङ्कस्थं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरम् तस्य चक्षुषुभे ताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य चिक्षेपबलवद्बली तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेपसुबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघङ्गृह्य भ्रामयामास वेगितः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बुमालेर्महोरसि तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्न रथो नाश्वास्तत्रा दृश्यन्तनीषवः सह तस्तरसा तेन जम्बुमाली महाबलः पपातनिहतो भूमौ चूर्णिताङ्गविभूषणः
जम्बुमालिञ्च निहतं किङ्करांश्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रो निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 44 सर्गः। 45 सर्गः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात्तस्मात् सप्तार्चिवर्चसः महाबलपरीवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वननिर्घोषैर्वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तटित्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तं तोरणस्थमवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैरृताम्बुदाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत्संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोघयामास तेषामाशुचरः कपिः रथवेगं च वीराणां विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वा निनदङ्घोरं त्रासयन्स्तां महाचमूं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाभ्यहनत् कांश्चित् पादैः कांश्चित् परन्तपः मुष्टिनाभ्यहनन् कांश्चिन्नखैः कांश्चिद्व्यदारयत् प्रममाथोरसा कांश्चिदूरुभ्यामपरान् कपिः केचित्तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दशभयार्दितं विनेदुर्विस्वरन्नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुधिरेणाथ स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वरैर्लङ्का ननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तमेव वीरोऽभिजगामतोरणम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 45 सर्गः। 46 सर्गः।
हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमम् सविरूपाक्षयूपाक्षौ दुर्धरञ्चैव राक्षसम् प्रघसंभासकर्णञ्च पञ्चसेनाग्रनायकान् सन्दिदेशदशग्रीवो वीरान्नयविशारदान् हनुमद्ग्रहणे व्यग्रान् वायुवेगसमान् युधे यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिश्शास्यतामिति यत्नैश्च खलु भाव्यं स्यात् तमसाद्यवनालयम् कर्म चापि समाधेयं देशकालाविरोधिनम् न ह्यहन्तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहम् भवेदिन्द्रेण वा सृष्टमस्मदर्थं तपोबलात् स नागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैर्मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविदादयः नैव तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहो न रूपपरिकल्पनम् महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामन् लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतस्थातुं न पर्याप्ता रणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षता रणे आत्मा रक्ष्यः प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुताशसमतेजसः रथैर्मत्तैश्च मातङ्गैर्वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैर्सर्वैश्चोपचिताबलैः ततस्तन्ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजोरश्मिमालिनं तोरणस्थं महासत्त्वं महावेगं महाबलम् महामतिं महोत्साहं महाकायं महाभुजं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाः शिताः पीतमुखाः शराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धशरैः शिरसि वानरः उत्पपातनदन्व्योम्नि दिशो दश विनादयन्
ततस्तु दुर्धरो वीरः सरथः सज्यकार्मुकः किरन्शरशतैस्तीक्ष्णैरभिपेदे महाबलः स कपिर्वारयामास तं व्योम्निशरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्ध्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकारकदनं भूयो व्यवर्धत च वेगवान् सदूरं सहसोत्पत्य धुर्धरस्य रथे हरिः निपपात महावेगो विद्युद्राशिर्गिरारिव ततः समथिताष्टाश्वं रथं भग्नाक्षकूबरं विहायन्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षावुत्पेतुः अरिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेऽम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्यभिहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य तमुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघानपवनात्मजः ततस्तान् स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रघसो हरिम् भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनमवस्थितं पट्टिशेन शिताग्रेण प्रघसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमम् सताभ्यां विक्षतैर्गात्रैरसृग्दिग्धतनूरुहः अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरेशृङ्गं समृगव्यालपादपं जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषं च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथैर्रथान् स कपिर्नाशयामास सहस्राक्ष इवासुरान् हतैर्नागैश्चतुरगैर्भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन् रणे निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 46 सर्गः। 47 सर्गः। सेनापतीन् 500 प्रमापितान् हनुमतासानुचरान् सवाहनान् समीक्ष्य राजा समरोद्धतोन्मुखं कुमारमक्षं प्रसमैक्षताग्रतः स तस्य दृष्ट्यर्पणसम्प्रचोदितः प्रतापवान् काञ्चनचित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो
द्विजातिमुख्यैर्हविषेव पावकः। ततो महद्बालदिवाकरप्रभं प्रतप्तजाम्बूनदजालसन्ततं रथं समास्थाय ययौ सवीर्यवान् महाहरिन्तं प्रति नैरृतर्षभः। ततस्तपःसङ्ग्रहसञ्चयार्जितं प्रतप्तजाम्बूनदजालशोभितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्ववरैः सुयोजितं सुरासुराधृष्यमसङ्गचारिणं रविप्रभं व्योमचरन् समाहितं सतूर्णमष्टासि यथाक्रमावेशितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा। दिवाकराभं रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः सपूरयन् खञ्चमहीं च साचलां तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितो रणस्थितं समर्थमासीनमुपागमत्कपिं सतं समासाद्य हरिं हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा स तस्य वेगं च कपेर्महात्मनः पराक्रमं चारिषुपार्थिवात्मजः विचारयन् स्वं च बलं महाबलो हिमक्षये सूर्य इवाभिवर्धते। सजातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थिरः संयति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिश्रितैः। ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः सबाणपाणिः प्रगृहीतकार्मुकः सहेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिं तयोर्बभूवाप्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् ववौ न वायुः प्रचचाल चाचलः कपेः कुमारस्य च वीक्ष्य संयुगं ननादचद्यौ रुदधिश्च चुक्षुभे ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविषानिवोरगान् समाधिसंयोगविमोक्षतत्त्वविच्छरानथ त्रीन् कपिमूर्ध्न्यपातयत् सतैः शरैर्मूर्ध्नि समन्निपातितैः क्षरन्नसृग्दिग्धविवृत्तलोचनः नवोदितादित्यनिभः शरांशुमान् व्यराजतादित्य इवांशुमालिकः ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्ष्य तं राजवरात्मजं रणे उदग्रचित्रायुधचित्रकार्मुकं जहर्षचापूर्यतचाहवोन्मुखः समन्दराग्रस्थ इवांशुमालिको विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधिराक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले वलाहको वृष्टिमिवाचलोत्तमे ततः कपिस्तं रणचण्डविक्रमं विवृद्धतेजो बलवीर्यसंयुतं कुमारमक्षं प्रसमीक्ष्य संयुगे
ननादहर्षाद्घनतुल्यविक्रमम् सबालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युः क्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः सतेन बाणैः प्रसभन्निपातितैश्चकारनादं घननादनिस्वनः समुत्पपाताशु नभः समारुतिर्भुजोरुविक्षेपणघोरदर्शनः समुत्पतन्तं समभिद्रवद्बली सराक्षसानां प्रवरः प्रतापवान् रथिश्रेष्ठतमः किरणशरैः पयोधरः शैलमिवाश्मवृष्टिभिः सतान् शरांस्तस्य विमोक्षयन् कपिश्चचार वीरः पथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन्मनोजवः संयतिचण्डविक्रमः तमात्तबाणासनमाहवोन्मुखं खमास्तृणन्तं विशिखैः शरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्ताञ्च समारुतात्मजः ततः शरैर्भिन्नभुजान्तरः कपिः कुमारवीरेण महात्मना नदन् महाभुजः कर्मविशेषतत्त्वविद्विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणी मे मतिरत्र जायते अयं महात्मा च महाश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्मगुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते मां प्रमुखाग्रतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयन्नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणन्त्वेव ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगन्तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकार वेगन्तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः सतस्य तानष्टहयान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् सतं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पतन् तपोभियोगादृशिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजानिलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह सपादयोर्दृढम् सतं समाविध्य सहस्रशः कपिर्महोरगङ्गृह्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः सभग्नबाहुरुकटिशिरोधरः क्षरन्नसृङ्निर्मथितास्थिलोचनः प्रभिन्नसन्धिः प्रविकीर्णबन्धनो
हतः क्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैर्हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणं तमेव वीरोऽभिजगामतोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 47 सर्गः। 48 सर्गः। ततस्तु रक्षोऽधिपतिर्महात्मा हनूमताक्षे निहते कुमारे मनः समाधाय सदेवकल्पं समादिदेशेन्द्रजितं सरोषः त्वमस्त्रविच्छस्त्रविदां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधनसञ्चितास्त्रः तवास्त्रबलमासाद्य नासुरानमरुद्गणाः न शेकुः समरे स्थातुं सुरेश्वरसमाश्रिताः न कश्चित्त्रिषु लोकेषु संयुगेन गतश्रमः भुजवीर्याभिगुप्तश्च तपसा चाभिरक्षितः देशकालविभागज्ञस्त्वमेव मतिसत्तमः न तेऽस्त्यशक्यं समरेषु कर्मणा न तेऽस्त्यकार्यं मतिपूर्वमन्त्रणे न सोऽस्ति कश्चित्त्रिषु सङ्ग्रहेषु वै न वेद यस्तेऽस्त्रबलं बलं च ते ममानुरूपं तपसो बलं च ते पराक्रमश्चास्त्रबलं च संयुगे न त्वां समासाद्य रणावमर्दे मनश्रमं गच्छति निश्चितार्थं निहताः किङ्कराः सर्वे जम्बुमाली च राक्षसः अमात्यपुत्रा वीराश्च पञ्चसेनाग्रयायिनः बलानि सुसमृद्धानि साश्वनागरथानि च सहोदरस्ते दयितः कुमारोक्षश्च सूदितः न हि तेष्वेव मे सारो यस्त्वय्यरिनिषूदन इदं हि दृष्ट्वा मतिमन्महद्बलं कपेः प्रभावं च पराक्रमं च त्वमात्मनश्चापि समीक्ष्य सारं कुरुष्व वेगं स्वबलानुरूपं बलावमर्धस्त्वयि सन्निकृष्टे यथा गतेषां यतिशान्तशस्त्रौ तथा समीक्ष्यात्मबलं परं च समारभस्वास्त्रविदां वरिष्ठ न वीरसेनागणशोच्यवन्ति न वज्रमादाय विशालसारं न मारुतस्यास्य गतेः प्रमाणं न चाग्निकल्पः करणेन हन्तुं तमेवमर्थं प्रसमीक्ष्य सम्यक् स्वकर्मसाम्याद्धिसमाहितात्मा स्मरंश्च दिव्यं धनुषोऽस्त्रवीर्यं व्रजाक्षतं कर्म समारभस्व न खल्वियं मतिश्रेष्ठा यत्त्वां सम्प्रेषयाम्यहम् इयं च राजधर्माणां क्षत्रियस्य मतिर्मता नानाशस्त्रेषु सङ्ग्रामे वैशारद्यमरिन्दम
अवश्यमेवं बोद्धव्यं काम्यश्च विजयो रणे। ततः पितुस्तद्वचनं निशम्य प्रदक्षिणं दक्षसुतप्रभावः। चकार भर्तारमदीनसत्त्वो रणाय वीरः प्रतिपन्नबुद्धिः। ततस्तैः स्वगणैरिष्टैरिन्द्रजित्प्रतिपूजितः युद्धोद्धतः कृतोत्साहः सङ्ग्रामं प्रत्यपद्यत। श्रीमान् पद्मपलाशाक्षो राक्षसाधिपतेः सुतः निर्जगाममहातेजाः समुद्र इव पर्वसु। सपक्षिराजोपमतुल्यवेगैर्व्यालैश्चतुर्भिः सिततीक्ष्णदंष्ट्रैः रथं समायुक्तमसह्यवेगं समारुरोहेन्द्रजिदिन्द्रकल्पः। सरथी धन्विनां श्रेष्ठः शस्त्रज्ञोऽस्त्रविदां वरः। रथेनाभिययौ क्षिप्रं हनुमान् यत्र सोऽभवत्। स तस्य रथनिर्घोषं ज्यास्वनङ्कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत्। सुमहच्चापमादाय शितशल्यांश्च सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः। तस्मिंस्ततः संयतिजातहर्षे रणाय निर्गच्छति चापबाणौ। दिशश्च सर्वाः कलुषा बभूवुर्मृगाश्च रौद्रा बहुधा विनेदुः। समागतास्तत्र तु नागयक्ष महर्षयश्चक्रचराश्च सिद्धाः। नभः समावृत्य च पक्षिसङ्घा विनेदुरुच्चैः परमप्रहृष्टाः। आयान्तं सरथं दृष्ट्वा तूर्णमिन्द्रजितं कपिः विननादमहानादं व्यवर्धत च वेगवान्। इन्द्रजित्तु रथं दिव्यमास्थितश्चित्रकार्मुकः धनुर्विस्फारयामास तटिदूर्जितनिस्वनम्। ततः समेतावति तीक्ष्णवेगौ महाबलौ तौ रणनिर्विशङ्कौ। कपिश्च रक्षोऽधिपतेश्च पुत्रः सुरासुरेन्द्राविव बद्धवैरौ। स तस्य वीरस्य महारथस्य धनुष्मतः संयतिसम्मतस्य। शरप्रवेगं व्यहनत्प्रवृद्धश्चचारमार्गे पितुरप्रमेयः। ततः शरानायततीक्ष्णशल्यान् सुपत्रिणः काञ्चनचित्रपुङ्खान्। मुमोच वीरः परवीरहन्ता सुसन्नतान् वज्रनिपातवेगान्। स तस्य तत्स्यन्दननिस्वनञ्च मृदङ्गभेरीपटहस्वनञ्च विकृष्यमाणस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात। शराणामन्तरेष्वाशु व्यवर्तत महाकपिः हरिस्तस्याभिलक्ष्यस्य मोघयन् लक्ष्यसङ्ग्रहम्। शराणामग्रतस्तस्य पुनः समभिवर्तत। प्रसार्य हस्तौ हनुमानुत्पपातानिलात्मजः। तावुभौ वेगसम्पन्नौ रणकर्मविशारदौ। सर्वभूतमनुग्राही चक्रतुर्युद्धमुत्तमम्। हनुमतो वेदनराक्षसोऽन्तरं न मारुतिस्तस्य महात्मनोऽन्तरम्। परस्परं निर्विषहौ बभूवतुः
समेत्य तौ देवसमानविक्रमौ ततस्तु लक्ष्ये स विहन्यमाने शरेष्वमोघेषु च सम्पतत्सु जगामचिन्तां महतीं महात्मा समाधिसंयोगसमाहितात्मा ततो मतिं राक्षसराजसूनुश्चकार तस्मिन् हरिवीरमुख्ये अवध्यतां तस्य कपेः समीक्ष्य कथन्निगच्छेदिति निग्रहार्थं ततः पैतामहं वीरः सोऽस्त्रमस्त्रविदां वरः सन्दधे सुमहातेजाः तं हरिप्रवरं प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् निजग्राह महाबाहुर्मारुतात्मजमिन्द्रजित् तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले ततोऽथ बुद्ध्वा स तदस्त्रबन्धं प्रभोः प्रभावाद्विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवैर्मन्त्रैर्ब्रह्मास्त्रमभिमन्त्रितं हनुमांश्चिन्तयामास वरदानं पितामहात् न मेऽस्त्रबन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरोः प्रभावात् इत्येव मत्वा विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः सवीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयं मम न जायते पितामहमहेन्द्राभ्यां रक्षितस्यानिलेन च ग्रहणे वापि रक्षोभिर्महान् मे गुणदर्शनः राक्षसेन्द्रेण संवादस्तस्माद् गृह्णन्तु मां परे स निश्चितार्थः परवीरहन्ता समीक्ष्यकारी विनिवृत्तचेष्टः परैः प्रसह्याभिगतैर्निगृह्य ननादतैस्तैः परिभर्त्स्यमानः ततस्तं राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमं बबन्धुषणवल्कैश्च द्रुमचीरैश्च संहतैः सरोचयामास परैश्च बन्धनं प्रसह्य वीरैरभिनिग्रहं च कौतूहलान् मां यदि राक्षसेन्द्रो द्रष्टुं व्यवस्येदिति निश्चितार्थः सबद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यं हि न बन्धमनुवर्तते अथेन्द्रजित्तु द्रुमचीरबद्धं विचार्य वीरः कपिसत्तमन्तं विमुक्तमस्त्रेण जगामचिन्तां नान्येन बद्धो ह्यनुवर्ततेऽस्त्रम् अहो महत्कर्म कृतं निरर्थकं न राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च मन्त्रे विहतेऽस्त्रमन्यत् प्रवर्तते संशयिता स्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानमवबुध्यत कृष्यमाणस्तु रक्षोभिस्तैश्च बन्धैर्निपीडितः हन्यमानस्ततः क्रूरैर्राक्षसैः काष्ठमुष्टिभिः
समीपं राक्षसेन्द्रस्य प्राकृष्यत स वानरः। अथेन्द्रजित्तं प्रसमीक्ष्य मुक्तमस्त्रेण बद्धं द्रुमचीरसूत्रैः न्यदर्शयत्तत्र महाबलन्तं हरिप्रवीरं सगणाय राज्ञे। तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमं राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन्। कोऽयं कस्य कुतो वात्र किं कार्यं को व्यपाश्रयः इति राक्षसवीराणां तत्र सञ्जज्ञिरे कथाः। हन्यतां दह्यतां वापि भक्ष्यतामिति चापरे राक्षसास्तत्र संक्रुद्धाः परस्परमथाब्रुवन्। अतीत्य मार्गं सहसा महात्मा स तत्र रक्षोऽधिपपादमूले ददर्श राज्ञः परिचारवृद्धान् गृहं महारत्नविभूषितं च। स ददर्श महातेजा रावणः कपिसत्तमं रक्षोभिर्विकृताकारैः कृष्यमाणमितस्ततः। राक्षसाधिपतिं चापि ददर्श कपिसत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्करम्। सरोषसंवर्तितताम्रदृष्टिर्दशाननस्तं कपिमन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समादिशत्तं प्रतिमन्त्रिमुख्यान्। यथाक्रमन्तैः स कपिर्विपृष्टः कार्यार्थमर्धः स च मूलमादौ निवेदयामास हरीश्वरस्य दूतः सकाशादहमागतोऽस्मि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 48 सर्गः। 49 सर्गः। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षो रक्षोऽधिपमवैक्षत। भ्राजमानं महार्हेण काञ्चनेन विराजता मुक्ताजालावृतेनाथ मकुटेन महाद्युतिं वज्रसंयोगसंयुक्तैर्महार्हमणिविग्रहैः हेमैराभरणैश्चित्रैर्मनसेव प्रकल्पितैः महार्हक्षौमसंवीतं रक्तचन्दनरूषितं स्वनुलिप्तं विचित्राभिर्विविधाभिश्च भक्तिभिः विपुलैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिर्दशभिर्वीरं भ्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरम् नीलाञ्जनचयप्रख्यं हारेणूरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाम्बुदम् बाहुभिर्बद्धकेयूरैश्चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैः पीनैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सूपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रमदाभिः समन्ततः
वालव्यजनहस्ताभिरारात् समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैर्निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिश्चतुर्भिर्बलदर्पितैः कृत्स्नं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैरन्यैश्च शुभबुद्धिभिः अन्वास्यमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसपतिं हनुमानतितेजसं विष्ठितं मेरुशिखरे सतोऽयमिवतो यदम् सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोधिपमवैक्षत भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यमहो सत्त्वमहोद्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयन् राक्षसेश्वरः स्यादयन् सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः सर्वे बिभ्यति खल्वस्माल्लोकाः सामरदानवाः अयं ह्युत्सहिते क्रुद्धः कर्तुमीकार्णवं जगत् इति चिन्तां बहुविधामकरोन्मतिमान् हरिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 49 सर्गः।